रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः द्वितीयः पाठः शब्द परिचयः एषा का एषा दोला दोला कुत्र अस्ति दोला उपवने अस्ति सा का सा घटिका घटिका किं सूचयति घटिका समयं सूचयति एते के किम एते कोकिले न एते चटके चटके किम कुरुतः एते विहरतः ते के ते चालिके स्तः ते किम कुरुतः ते वाहनं चालयतः एताः काः एताः स्थालिकाः किम एताः गोलाकाराः आम एताः गोलाकाराः एव ताः काः ताः अजाः ताः किं कुर्वन्ति ताः चरन्ति शब्दार्थाः एषा यः स्त्रीलिङ्गं दोला झूला कुत्र कहाँ उपवने बगीचे में घटिका घड़ी सूचयति सूचित करती है कोकिले दो कोयल एते ये द्विवचन स्त्रीलिंग चटके दो गौरैया कुरुतः करती हैं विहरतः फुदक रही हैं चालिके दो महिला ड्राइवर चालयतः चलाती हैं एताः ये बहुवचन स्त्रीलिंग स्थालिकाः थालियां आम हां एव ही अजाः बकरियां चरन्ति चरती हैं अभ्यासः उच्चारणं कुरुता छात्रा लता प्रयोगशाला लेखिका शिक्षिका पेटिका माला सेविका नौका छुरिका कलिका गायिका चित्राणि दृष्ट्वा पदानि उच्चार्यत सूचिका पिपीलिका कुञ्चिका द्विचक्रिका उत्पीठिका मक्षिका अग्निपेटिका मापिका वीणा